नमो रुद्राय कपालिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय पतये वृक्षाणां पतये नमो नमो नां पतये नमो नमो भवस्य देव्यै जगतां पतये नमो नमो रुद्राय कपालिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय पतये वृक्षाणां पतये नमो नमो मन्त्रिणे सृजस्सामान्यतिरे छन्दांसिजत्ये तस्मात् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते चक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वाति नान्यः पन्था विद्युत्याय तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमायानुमध्ये वेदाहमेतं पुरुषं महान्तम् आदित्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाय अमुं मनिषाय प्रयुतो ब्रह्मचारी सादेवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत् प्रजन्ये ब्रह्मा तिष्ठतो तानयो विष्णुस्तिष्ठतो अश्वयोर्हर्षतिष्ठतो नमो रुद्राय कपालिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय पतये वृक्षाणां पतये नमो नमो